उभेरोदनद श्रीमान् यक्षेशो गुह्यकेश्वरः निधीशः शङ्करशको महालक्ष्मी निवासभूः महापद्मनिधीशश्च पूर्णपद्मनिधीश्वरः शङ्काख्यनिधिनादश्च मकराख्यनिधिप्रियः सुकच्छपनिधीशश्च मुकुन्दनिधिदायकः कुन्दाख्यनिधिनादश्च नीलनित्यधिपो महान् वरनिधि अधिपः पूज्यः लक्ष्मी साम्राज्यदायकः तथैविलपिलोपथ्यो कोशाधीशकुलोचितः अश्वारूढो विश्ववन्द्यः विशेषज्ञो विशारदः नळकूपरदातश्च मणिग्रीवपिता तथा कूटमन्त्री वैश्वानरः चित्रलेखामनप्रियः एकपिङ्गोच्छलाधीशः पौलस्त्यो नरवाहनः कैलासशैलनिलयः राज्यदो रावणाग्रजः चित्रचैत्ररथोद्यानः विहारः सुकुतूहलः महोत्साहो महाप्रज्ञः सदा पुष्पकवाहनः सार्वभौमो शङ्खनादश्च सोमसौम्यदिकीश्वरः पुण्यात्मा पुरुहूतः श्रीः सर्वपुण्यजनेश्वरः नित्यकीर्तिनिधिवेत्ता लङ्काप्रक्तननायकः यक्षः परमशान्तात्मा यक्षराट्यक्षिणीवृतः किन्नरेशः किं पुरुषनादः गङ्गायुधो वशी ईशानदक्षपार्श्वस्थ वायुवामसमाश्रयः धर्ममार्गैकनिरतः धर्मसम्मुखसंस्थितः नित्येश्वरोदनाध्यक्षो अष्टलक्ष्म्याश्रितालयः मनुष्यधर्मा सद्वृद्धो कोशलक्ष्मी समाश्रितः